ദശകം 23, ദക്ഷചരിതം, ചിത്രകേതു ഉപാഖ്യാനം. പ്രാചേതസസ്തു ഭഗവന്നപരോ he ദക്ഷഃ त्वत्सेवनं व्यथितसर्गविवृद्धिकामः आविर्बभूविध तदा लसदष्टबाहुः तस्मै वरं ददित तां च वधूमसिक्नीम्। तस्यात्मजास्त्वयुदमेष पुनः सहस्रं श्रीनारदस्य वचसा तव मार्गमापुः। नैकत्र वासमृषये समुमोच शापं भक्तोत्तमस्तु ऋषिरनुग्रहमेव मेने। षष्ट्या तथो दुहितृभिः सृजतौ कुलौघान् दौहित्रसूनुरधतस्य स विश्वरूपः। त्वत्स्तोत्रवर्मिदमजा पयदिन्द्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः। प्राक्शूरसेन विषये किल चित्रकेतुः पुत्राग्रही नृपतिरङ्गिरसप्रभावाद् लब्ध्वैकपुत्रमथ तत्र हते सपत्नी सङ्घैरमुह्य दवशस्तव माययासौ। तं नारदस्तु सममङ्गिरसा दयालुः सम्प्राप्य तावदुपदर्श्य सुतस्य जीवं। कस्यास्मि पुत्र इति तस्य गिरा विमोहं त्यक्त्वा त्वदर्चनविधौ नृपतिं न्ययुङ्क्त। स्तोत्रं च मन्त्रमपि नारददोधलब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन्। विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमदिरन्वभजत् भवन्तम्। तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुदिसिद्धगणावृतेन प्रादुर्भवन्नचिरतो नुदिभिः प्रसन्नः दत्त्वात्मतत्त्वमनुगृह्य तिरोदधात। त्वद्भक्तमौलिरध सोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामं सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्घादिरेकरहितो ललितं चचार। अत्यन्तसङ्गविलयाय भवत्प्रणुन्नः नूनं सरौप्यगिरिमाप्य महत्समाजे निःशङ्कमङ्गकृत वल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे। निःसम्भ्रमस्त्वय मयाचिदशापमोक्षः वृत्रासुरत्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्त्वकथनै समरे विचित्रं शत्रोरभि भ्रममपास्य गतपदं ते। त्वत्सेवनेन दिदिरिन्द्रवधोद्यतापि तान् प्रत्युतेन्द्र सुहृदो मरुतोऽभिलेभे। दुष्टाशयेऽपि शुभदैव भवन्निषेवा तत्तादृशस्त्वमव मां पवनालयेश। गोपिका जीवनस्मरणं गोविन्द गोविन्द। नारायण अखिलगुरो भगवन्नमस्ते।